वेलकम टू ईपीजी पाठशाला ईपीजी पाठशालायाः कृते भवद्भ्यः सर्वेभ्यः स्वागतं व्याहरामि। अहं श्रीपाद सत्यनारायणमूर्तिः। अद्य वैयाकरण सिद्धांत लघुमञ्जूषायां निपातार्थ प्रकरणे इवार्थ विचारः इति अंशं पाठयामि। अस्य पाठस्य मुख्याः अंशाः भवन्ति शरैरुस्रैरिव इत्यत्र इव शब्दस्य द्योतकत्वम्। द्वितीयः अंशः इवार्थस्य करणत्वविचारः। तृतीयः अंशः निपातानां द्योतकत्वं वाचकत्वञ्च भाष्यसम्मतमिति प्रतिपादनम्। ततः शरैरुस्रैः इत्यत्र इवस्य द्योतकत्वे आक्षेपः। तदुत्तरं चन्द्रैव मुखम् आह्लादकम् इत्यादिस्थले बोधविवरणम्। अन्तिमः अंशः परमतरीत्या इव शब्दस्य वाचकत्वं तस्य निरासः। एते अस्य पाठस्य मुख्याः अंशाः। उपोद्घातः: निपातानां द्योतकत्वं वाचकत्वञ्च उभयमपि सम्मतम्। इव शब्दस्य तावत् द्योतकत्वम्। एकम् उदाहरणम्: शरैरुस्त्रैरिवोदीत्यान् उद्धरिष्यन् रसानिव। तस्य वाचकत्वे उस्रस्य अकरणत्वात् तदुत्तरतृतीयायाः नैरर्धक्यम् असाधुत्वञ्च स्यात्। इवार्थसदृशस्य करणत्वे ततः तृतीया विभक्तौ तस्याः श्रवणप्रसङ्गः। अध शब्दानुशासनम्। शब्दानुशासनम् नाम शास्त्रम् अधिकृतम् वेदितव्यम्। तत्र किमुक्तम्? अध शब्दस्य वाचकत्वम् उपपादितम् वर्तते उद्योते। निपातानाम् द्योतकत्वे अधिपरि अनर्थकौ इति सूत्रस्थम् भाष्यम् प्रमाणम्। निपातानाम् वाचकत्वस्वीकारादेव निर्मक्षिकम् इत्यादो पूर्वपदार्थप्रधानः अव्ययीभावः इति भाष्यम् सङ्गच्छते। इवादि समव्यवहारस्थले चन्द्रादौ उपमानताम् इवादिः द्योतयति। उपमानत्वञ्च साधारणधर्मवत्वेन ईषदितरपरिच्छेदकत्वम्। तद्धर्मवत्वेन परिच्छेद्यत्वम् उपमेयत्वम्। एतावता ग्रन्थेन एतावत्पर्यन्तम् निपातानाम् द्योतकत्वम् वाचकत्वम् उभयमम् भाष्यसम्मतम् इति विचारितम्। स्थालीपुलाकन्यायेन अस्मिन् प्रकरणे इवार्थः कः इति विचार्यते। ततः प्रतस्थे कौबेरीम् भास्वानिव रघुर्दिशम् शरैरुस्त्रैरिवोदीच्यान् उद्धरिष्यन् रसानिव। रघुवंशे अयम् श्लोकः। कोवार्थः? रघुः भास्वानिव सूर्यैव शरैः बाणैः उस्रैः किरणैः इव उदीच्यान् अर्थात् उदग्भवान् नृपान् रसानिव उदकानिव उद्धरिष्यन् नाम उन्मूलयिष्यन् कौबेरीम् दिशम् प्रतस्थे अर्थात् उदीचीयम् दिशम् प्रतस्थे इत्यर्थः। अत्र उस्रसदृशैः शरैः रससदृशान् उदीच्यान् उद्धरिष्यन् कौबेरीम् दिशम् भास्वानिव रघुः प्रतस्थे इत्युक्तम्। अत्र उस्रादिशब्दानाम् तत्सदृशपरत्वे इव शब्दस्य द्योतकत्वे यः अर्थः उक्तः सः अर्थः उपपद्यते। उस्रशब्दस्य तत्सदृशार्थकत्वेन नाम उस्रसदृशाः इति समानाधिकरणनामार्थयोः अभेदेन अन्वयः इति व्युत्पत्तिः वर्तते। तेन तया व्युत्पत्त्या उस्रसदृशाभिन्नैः शरैः इत्यर्थः वक्तुम् शक्यते। निपातानाम् यदि द्योतकत्वम् नाङ्गीक्रियेत तर्हि को वा दोषः? प्रत्ययानाम् प्रकृत्यर्थान्वितस्वार्थबोधकत्वम् इति नियमः वर्तते।
तादृश नियम विरोधः प्रसज्येत। कथम् उपपाद्यते? उस्रैः करणे तृतीय उद्धरणक्रियायाम् उस्राणाम् करणत्वम् न सम्भवति। अत्र आक्षेपः क्रियते उस्रस्य करणत्वम् मास्तु, करणत्वाभावेऽपि उस्रसदृशस्य करणत्वम् सम्भवति किल। सदृशाभिन्न शराणाम् करणत्वात् कतोऽपि कर्म भीष्मादयोऽपि इति भाष्यं वर्तते। कतोऽपि कर्म भीष्मादीनामपि कर्मत्वम् उपपादितम्, एवञ्च सदृशस्यापि करणत्वम् उपपद्यते इति चेत् समाधानमुच्यते। उस्रसदृशस्य करणत्वेऽपि उस्रस्य अकरणत्वात् उस्रपदोत्तर तृतीयायाः नैरर्थक्यम्, एवं तस्याः असाधुत्वं च स्यात्। इव शब्दस्य वाचकत्वे अयं दोषः। प्रतियोगिविशिष्टः सदृशः इवार्थः। इव शब्दस्य वाचकत्वे इदानीं प्रतियोगिविशिष्टः सदृशः इवार्थः। तत्र प्रतियोगिनी उस्रस्य अभेदेन अन्वयः, सदृशस्य कुत्र अन्वयः? अभेदेन शरेषु अन्वयः। एवञ्च कथं तत्र बोधः? उस्राभिन्न प्रतियोगि विशिष्ट सदृशाभिन्नैः शरैः इति तत्र अर्थः जायते। अस्मिन् पक्षे उपमानोपमेययोः समानविभक्तिकत्वनियमात् तत्र उस्रैः तृतीया विभक्तिः सिध्यति। इवार्थः सादृश्यम्। अपरः पक्षः प्रतियोगि विशिष्ट सदृशार्थकः इति एकः पक्षः। सादृश्यम् तत्र प्रतियोगितया उस्रस्य अन्वयः, आश्रयत्वसम्बन्धेन सादृश्यस्य शरेषु अन्वयः। एवञ्च अस्मिन् पक्षे कथम् बोधः? उस्रनिष्ठप्रतियोगितानिरूपकम् यत् सादृश्यम् तदाश्रयाः शराः इति बोधः। अस्मिन् पक्षे उस्रस्य अकरणत्वात् उस्रपदोत्तरतृतीयायाः नैरर्थक्यम् असाधुत्वञ्च। इवार्थ सदृशस्य करणत्वेऽपि इवार्थ सदृशस्य करणत्वम् उस्रपदोत्तरतृतीयाप्रत्ययेन बोधयितुम् नैव शक्यते। उस्रपदोत्तरतृतीया उस्रस्य करणत्वम् बोधयितुम् शक्यते, इवार्थसदृशस्य करणत्वम् उस्रपदोत्तरतृतीयाप्रत्ययेन नैव बोध्यते। प्रत्ययविधानावधित्वरूपप्रकृतित्वस्य इव शब्दे अभावात्, अर्थात् प्रत्ययविधानावधित्वरूपप्रकृतित्वम् इव शब्दे नास्ति, उस्रशब्दे अस्ति किल। प्रत्ययविधानावधित्वरूपप्रकृतित्वम् उस्रशब्दे वर्तते, तथापि उस्रशब्दार्थस्य करणत्वम् नास्ति। किञ्च कर्तृकरणयोस्तृतीया सौजसमोच्छस् द्व्येकयोर्द्विवचनैकवचने एतेषाम् एकवाक्यतया विधायकत्वम् इति सिद्धान्तपक्षः। तत्पक्षे प्रातिपदिकात् करणे एकत्वादौ स्वादयः प्रत्ययाः भवन्ति इत्यर्थः। इव शब्दः असत्त्वार्थकः, अद्रव्यार्थकः, अतः इव शब्दोत्तरम् तृतीयायाः उत्पत्तिरेव न सम्भवति। इवार्थस्य करणत्वे सत्त्वार्थकत्वात् चादयो सत्त्वे निपातत्वाभावे स्वरादिनिपातमव्ययम् अव्ययसंज्ञा तत्र न प्राप्नोति। यदि अव्ययसंज्ञा न स्यात् तर्हि अव्ययादात् सुपः सुपः लुक् न स्यात्। यदि न स्यात् तर्हि इव शब्दोत्तर तृतीयायाः श्रवणप्रसङ्गः। अतः अव्ययेभ्यः प्रथमैकवचनस्यैव प्रवृत्तिः, एवञ्च इव शब्दात् तृतीयायाः अभावेन सदृशस्य करणत्वम् नैव लभ्यते। अव्ययेभ्यः सर्वविभक्तिः इति पक्षः, सर्वासाम् विभक्तीनाम् उत्पत्तिः अव्ययेभ्यः जायते, उत्पत्तावपि लुका तेषाम् लोपः, अतः लुप्तत्वात् तेषाम्
श्रवणं नास्ति किञ्च सर्वविभक्तीनां एकवचनमेव उत्पद्यते इति पक्षे बहुवचनाभावात् इष्टसिद्धिः उस्रैः इष्टसिद्धिः न भवति किञ्च अव्ययेभ्यः विभक्तिः कुतः क्रियते साधुत्वसम्पादनाय अपदन्न प्रयुञ्जेत अतः तदर्थं सामान्यतः विभक्तिः प्रथमैकवचनम् अव्ययेभ्यः क्रियते तासां सार्धक्यं किमपि नास्ति विभक्त्यर्थ अप्रधाननिपातार्थस्य कारकत्वेन अन्वयः नास्ति अतः इव शब्दस्य द्योतकत्वमेव न तु वाचकत्वम् निपातानां द्योतकत्वं वाचकत्वं वा इति प्रश्नः भवति परन्तु निपातानां द्योतकत्वम् इष्यते वाचकत्वं च इष्यते उभयमपि भाष्यारूढम् द्योतकत्वमेवेति वा अथवा वाचकत्वमेवेति वा इति नियमः नास्ति तत्र प्रमाणं प्रदर्श्यते पस्पशान्निके अध शब्दानुशासनम् किमुक्तं तत्र शब्दानुशासनम् नाम शास्त्रम् अधिकृतं वेदितव्यम् इत्युक्तम् अधशब्दः अत्र सन्दर्भे वाचक एव इति तत्र उद्योत्वे स्पष्टम् निपातानां द्योतकत्वं वाक्यपदीये निर्णीतमिति तत्र अधशब्दानुशासनम् इति भाष्यव्याख्यानसन्दर्भे तत्र कैयटे स्पष्टं वर्तते एवम् उद्योते च निपातानां द्योतकत्वञ्च इत्येवमर्थ इति उद्योते अपि स्पष्टीकृतम् एवञ्च एतद्भाष्यं निपातानां वाचकत्वे प्रमाणम् निपातानां द्योतकत्वे अधिपरि अनर्थकौ इति सूत्रस्थं भाष्यं प्रमाणत्वेन प्रदर्श्यते अधिपरि अनेन सूत्रेण किं विधीयते कर्मप्रवचनीयसंज्ञा तत्र भाष्ये किमर्थम् अधिपर्योः अनर्थकयोः कर्मप्रवचनीयसंज्ञा उच्यते इति प्रश्नः कृतः तदुत्तरं तत्र अनर्थकयोः क्रियायोगः न भवति संज्ञान्तरबाधनार्थं संज्ञाविधानं नोपयुज्यते नापि परियोगे पञ्चम्यपान् परिभिः इति पञ्चमी विधानार्थमपि तस्य उपयोगः नास्ति अप इच्छनेन साहचर्यात् अपपरि साहचर्यात् वर्जनविषयपरियोगे कर्मप्रवचनीयसंज्ञायाः विधानात् अपादानसद्भावे च अधिशब्दस्य प्रयोग इव परियोगे परियोगे तन्निमित्तायाः पञ्चम्याः सिद्धत्वात् इति तत्र प्रश्नः कृतः किल किमर्थम् अधिपर्योः अनर्थकयोः कर्मप्रवचनीयसंज्ञा इति येन प्रश्नः कृतः तस्य अयमाशयः भाष्ये एकं समाधानम् उक्तम् अस्य प्रश्नस्य तेन अपरितोषात् अथवा इति समाधानान्तरम् उक्तम् किं समाधानमुक्तम् अथवा नियमौ अनर्थकौ किं तर्हि अनर्थकौ इत्युच्यते अनर्थान्तरवाचिनौ अनर्थकौ धातुना उक्तां क्रियाम् आहतु तदविशिष्टं भवति यथा शङ्के पयः यस्य शब्दस्य वाच्यं योच्यं वा वस्तु न सम्भवति तस्य वाक्यार्थे अनुपयोगात् तादृशस्य प्रयोग अनुपपत्तिः अतः ज्योच्यार्थेन अर्थवत्त्वम् एतस्यापि एषितव्यम् इति प्रदीपे उद्योते च स्पष्टतया उल्लिखितं वर्तते अतः अनर्थान्तरवाचिनौ अनर्थकौ इति अनर्थकौ सुतराम् अर्थरहितौ इत्यर्थः नास्ति निपातानां वाचकत्वे अव्ययं विभक्ति इत्यादि सूत्रस्थं भाष्यं प्रमाणम् तत्र भाष्ये
किमुक्तम् अव्ययार्थाः इमे निर्दिश्यन्ते येषु अर्थेषु यदव्ययम् वर्तते तत् सुबन्तेन सह समस्यते इत्युक्तम्। तत्र कैयटेन किमुक्तम् अव्ययम् समृद्ध्यर्थादीनाम् समृद्ध्यादीनाम् वाचकम् इति स्पष्टतया कैयटेन उल्लिखितम् वर्तते। एवञ्च निपातानाम् वाचकत्वम् लक्ष्यानुरोधेन द्योतकत्वञ्च सम्भवति। भाष्यान्तरेण निपातानाम् केषाञ्चित् वाचकत्वम् इदानीम् निरूप्यते। निपातानाम् वाचकत्वस्वीकारादेव निर्मक्षिकम् इत्यादौ पूर्वपदार्थप्रधानः अव्ययी भावः इति पूर्वपदार्थप्राधान्यम् भाष्योक्तम् सङ्गच्छते। सम्प्रोधश्च कटच् इति पाणिनेः अनुशासनम्। तेन किम् विधीयते? क्रियाविशिष्टसाधनवाचकात् सम्प्र आभ्याम् स्वार्थे कटच् सम्प्रावुत् एतेभ्यः स्वार्थे कटच् प्रत्ययः। सङ्कटम् प्रकटम् उत्कटम् कोऽर्थः? यथासङ्ख्यम् सङ्गतम् प्रज्ञातम् उद्धतम् इति क्रमेण अर्थः। उद्गतानि इत्यर्थे उपसर्गाच्छन्दसि धात्वर्थे इति सूत्रेण उच्छब्दात् वतिः। निपातानाम् वाचकत्वस्वीकारादेव सङ्कटम् इत्यादौ एवम् उद्वतः इत्यादावपि उत्समादेः उद्गतसङ्गतरूपक्रियाविशिष्टसाधनवाचकत्वम् भाष्योक्तम् सङ्गच्छते। अत्र शङ्का क्रियते शरैरुश्रैः इत्यत्र युवस्य द्योतकत्वेऽपि उस्रशब्दस्य उस्रसदृशार्थकत्वेन उस्रसदृशैः शरैः इत्यर्थे उस्राणाम् करणत्वाभावात् उस्रैः तृतीया विभक्तिः कथम् उत्पद्यते? उपमानोपमेययोः समानविभक्तिकत्वम् इति नियमः नास्ति। अतः उपमेयसमानविभक्तिकत्वम् उपमानस्य इति वक्तुम् न शक्यते किल इति प्रश्नः कृतः। पदसंस्कारपक्षे अयम् दोषः उस्रैः इति तत्र सम्पादनीयम्। अनन्तरम् इव तदनन्तरम् शरैः तेषाम् योगः। यद्यपि वाक्यसंस्कारपक्षे उस्राभिस् इव शराभिस् इति पक्षे उस्रसदृशरूपमुस्रपदार्थस्य करणरूपशरैः अभेदान्वयः। एवञ्च कटम् भीष्मम् कुरु इत्यादौ कट एव कर्म तत्सामानाधिकरण्यात् भीष्मादिभ्योऽपि द्वितीया इति अनभिहिते सूत्रे भाष्ये उक्तम्। तद्वत् तत्समानाधिकरणस्यापि द्वितीयाद्युत्पत्तौ नियामकत्वलाभात् प्रकृते तृतीया सुलभा। तथापि द्योत्यार्थस्य सर्वदा विशेषणत्वम् इति सिद्धान्तः। अतः मुस्रसदृश इति सदृशस्य विशेष्यत्वम् नोपपद्यते। अतः उक्तबोधः न सम्भवति उस्रसदृशाभिन्न इति चेत् उच्यते ज्योत्यार्थस्य विशेषणत्वम् इष्यते विशेष्यत्वम् नेष्यते इव यथा इत्यादीनाम् स्वसमहृव्याहृते उपमानता द्योतकत्वम्। उदाहरणम् चन्द्र इव मुखम्। अत्र इवादिः स्वसमहृव्याहृते चन्द्रादौ उपमानत्वम् द्योतयति। चन्द्रादेः तत्सदृशार्थकत्वे इवादीनाम् तात्पर्यग्राहकत्वम् नास्ति। किञ्च इवादिसमहृव्याहृतस्य चन्द्रादेः उपमानत्वेन प्रतीतेः उभयसाधारणधर्मविशिष्ट उपमेयप्रतीतिम् विना अनुपपत्या उपमाने उपमेये च उभयत्रापि साधारणधर्मबोधे तात्पर्यम् ग्राहकत्वम् एवम् इवादेः। अत्र शङ्का जायते
ಉಪಮಾನತ್ವ ಪ್ರತೀತೇ ಉಪಮೇಯ ಪ್ರತೀತಿ ಸಾಪೇಕ್ಷತ್ವೇಪಿ ಉಭಯ ಸಾಧಾರಣ ಧರ್ಮವದ ಉಪಮೇಯ ಪ್ರತೀತಿ ಸಾಪೇಕ್ಷತ್ವಂ ಕಥಂ ಇತಿ ಪ್ರಶ್ನ. ತಸ್ಯ ಸಮಾಧಾನ ಮುಚ್ಯತೆ ಉಪಮಾನತ್ವಂಚ ಸಾಧಾರಣ ಧರ್ಮವತ್ವೇನ ಈಶದಿತರ ಪರಿಚ್ಛೇದಕತ್ವಂ ತತ್ ಉಪಮಾನತ್ವಂ. ಇವಂ ಸಾಧಾರಣ ಧರ್ಮವತ್ವೇನ ಪರಿಚ್ಛೇದ್ಯತ್ವಂ ಉಪಮೇಯತ್ವಂ ಉಪಮಾನತ್ವೇನ ಪ್ರತೀತಿ ತಾದೃಶ ಧರ್ಮವದ ಉಪಮೇಯ ಪ್ರತೀತಿಂ ವಿನಾ ಅನುಪಪನ್ನ. ಅತಃ ಉಭಯತ್ರಾಪಿ ಇವಾದೀನಾಂ ಸಾಧಾರಣ ಧರ್ಮಬೋಧೇ ತಾತ್ಪರ್ಯ ಗ್ರಾಹಕತ್ವಂ ಅಂಗೀಕಾರ್ಯಂ. ಅತ್ರ ಉಪಮಾನಾನಿ ಸಾಮಾನ್ಯ ವಚನೈಃ ಇತಿ ಸೂತ್ರಸ್ಥಂ ಭಾಷ್ಯಂ ಪ್ರಮಾಣಂ. ತತ್ರ ಕಿಮುಕ್ತಂ ಕಿಂ ಸರ್ವಧಾ ಭೇದೇ ಉಪಮಾನೋಪದೇಯೋ ವಾ ಉತ ಅಭೇದೇ ಇತಿ ಪ್ರಶ್ನಃ ಕೃತಃ. ಉಭಯತ್ರಾಪಿ ಸಾಧಾರಣ ಧರ್ಮ ಅಸಂಭವಾತ್ ಇವಾದೀನಾಂ ನಿರರ್ಥಕತ್ವಂ ಕುತ್ರ ಗೌರಿವ ಗೌ ಗೌರಿವ ಅಶ್ವ ಇತ್ಯಾದಿವತ್ ಇತ್ಯುಕ್ತ್ವಾ ತದುತ್ತರಂ ಭಾಷ್ಯೇ ಏವಂ ತರಿಹಿ ಯತ್ರ ಕಿಂಚಿತ್ ಸಾಮಾನ್ಯಂ ಕಶ್ಚಿಚ್ಚ ವಿಶೇಷಃ ತತ್ರ ಉಪಮಾನೋಪಮೇಯೇ ಭವತಃ ಸಾಮಾನ್ಯಂ ವಿಶೇಷಃ ಯತ್ರ ತತ್ರ ಉಪಮಾನೋಪಮೇಯ ಭಾವಃ ಇತ್ಯುಕ್ತಂ. ಯತ್ರ ವಿಶೇಷ ರೂಪೇಣ ಅರ್ಥಾತ್ ತತ್ತದ್ರೂಪೇಣ ಭೇದಾವಗತಿಃ ಸಾಧಾರಣ ಧರ್ಮ ರೂಪೇಣ ಅಭೇದಾವಗತಿಶ್ಚ ತತ್ರ ಉಪಮಾನೋಪಮೇಯ ಭಾವಃ ಇತಿ ತಸ್ಯ ಅರ್ಥಃ. ಉಪಮಾನೇ ಉಪಮೇಯೇ ಚ ಉಭಯತ್ರಾಪಿ ಸಾಧಾರಣ ಧರ್ಮಾನ್ವಯಃ ಇತ್ಯತ್ರ ಕಾವ್ಯಪ್ರಕಾಶಾದಿಕಂ ಪ್ರಮಾಣಂ ಭವಿತು ಅರ್ಹತಿ. ಕಾವ್ಯಪ್ರಕಾಶಾದೌ ಅಯಂ ವಿಷಯಃ ಸ್ಪಷ್ಟತೆಯ ಉಲ್ಲಿಖಿತಃ. ಕಾವ್ಯಪ್ರಕಾಶೇ ದಶಮೋಲ್ಲಾಸೇ ಲಿಂಗವಚನಭೇದರೂಪ ಉಪಮಾದೋಷ ನಿರೂಪಣಾವಸರೇ ಉಪಮಾಯಾಂ ಉಪಮಾನೋಪಮೇಯೋ ಭಿನ್ನಲಿಂಗತ್ವಂ ಏವಂ ಭಿನ್ನವಚನತ್ವಂ ಚೇತಿ ದೋಷದ್ವಯಂ ಪ್ರಾಚೀನೈರುಕ್ತಂ ತದಪಿ ಭಗ್ರಪ್ರಕ್ರಮತಾಯಾಂ ಅಂತರ್ಭವತಿ. ಭಿನ್ನಲಿಂಗತ್ವಂ ಲಿಂಗಭೇದಃ ವಚನಭೇದಃ ಉಪಮಾದೋಷಃ ಭಗ್ನಪ್ರಕ್ರಮತ್ವರೂಪ ದೋಷೇ ಏವ ತಾದೃಶಂ ದೋಷದ್ವಯಂ ಅಂತರ್ಭವತಿ ಇತ್ಯುಕ್ತಂ. ಉಪಮಾನೋಪಮೇಯೋ ಲಿಂಗವಚನ ಭೇದೋಪಿ ಯದಿ ಸಾಧಾರಣತ್ವೇನ ವಿವಕ್ಷಿತಂ ಧರ್ಮಂ ಅಸಾಧಾರಣ ರೂಪಂ ಕುರ್ಯಾತ್ ತದಾ ಉಪಮಾನಸ್ಯೈವ ಉಪಮೇಯಸ್ಯೈವ ವಾ ತದ್ಧರ್ಮ ಸಂಬಂಧಃ ಸ್ಯಾತ್. ಏವಂ ಸತಿ ವಿಶೇಷಣಭೂತ ಸಾಧಾರಣ ಧರ್ಮ ಸಹಿತಸ್ಯೈವ ತಸ್ಯ ವಸ್ತುನಃ ಉಪಮಾನತ್ವಂ ಉಪಮೇಯತ್ವಂ ವಾ ಭವತಿ. ತಚ್ಚ ಉಪಮಾನತ್ವಂ ಉಪಮೇಯತ್ವಂ ವಾ ಲಿಂಗವಚನ ವಿಪರಿಣಾಮೇನ ಯಥಾ ಕಥಂಚಿದ ಅನ್ವಯಃ ಇತಿ. ತಚ್ಚ ಉಪಮಾನತ್ವಂ ಉಪಮೇಯತ್ವಂ ವಾ ಲಿಂಗವಚನ ವಿಪರಿಣಾಮೇನ ಯಥಾ ಕಥಂಚಿದ ಅನ್ವಯಂ ಪ್ರಾಪ್ತೇನ ಧರ್ಮೇಣ ಪ್ರತೀಯತೆ ಇತಿ ಪ್ರಕ್ರಾಂತಸ್ಯ ಉಪಮಾಲಂಕಾರಸ್ಯ ಝಟಿತಿ ಪ್ರತೀತೇಃ ಅನನುಭವಾತ್ ಭಗ್ನ ಪ್ರಕ್ರಮ ರೂಪತ್ವಂ ಇತಿ ಕಾವ್ಯಪ್ರಕಾಶ ಗ್ರಂಥಸ್ಯ ಅರ್ಥಃ. ಲಿಂಗಭೇದ ಏಕಂ ಉದಾಹರಣಂ ಚಿಂತಾರತ್ನ ವಿವಚ್ಯುತೋಸಿ ಕರತೋ ಧಿಂಗ್ಮಂದ ಭಾಗ್ಯಸ್ಯ ಮೇ. ಅತ್ರ ಚಿಂತಾರತ್ನಮಿವ ಚ್ಯುತಃ ಉಪಮೇಯೇ ಉಪಮೇ ಪುಂಸಿ ಚ್ಯುತಃ ಇತಿ ಸಾಧಾರಣ ಧರ್ಮ. ಉಪಮಾನೇ ಚಿಂತಾರತ್ನೇ ಚ್ಯುತಂ ಇತಿ ಲಿಂಗವಿಪರಿಣಾಮೇನ ಅನ್ವಯಃ. ಏವಂಚ ಉಭಯತ್ರ ಸಾಧಾರಣ ಧರ್ಮಾನ್ವಯಃ ಇತಿ ಸಿದ್ಧಂ. ಏವಂಚ ಇವಾದೀನಾಂ ಸ್ವಸಮವಿವ್ಯಾಹೃತೇ ಉಪಮಾನತಾ ದ್ಯೋತಕತ್ವಂ ಉಭಯತ್ರಾಪಿ ಸಾಧಾರಣ ಧರ್ಮಬೋಧೇ ತಾತ್ಪರ್ಯ ಗ್ರಾಹಕತ್ವಂ ಉಭಯಂ ಇವಾದೀನಾಂ ಇತಿ ಫಲಿತಂ. ಚಂದ್ರ ಇವ ಮುಖಂ ಆಹ್ಲಾದಕಂ ಇತ್ಯಾದೌ ಕಥಂ ಬೋಧಃ ಆಹ್ಲಾದಕೋಪಮಾನಭೂತ ಚಂದ್ರಾಭಿನ್ನಂ ಆಹ್ಲಾದಕಂ ಮುಖಂ ಇತಿ ಬೋಧಃ. ಇವಾದಿ ಸಮವಿವ್ಯಾಹಾರೇ ಉಕ್ತರೀತ್ಯಾ
చంద్రాభిన్నం ఇది అభేదాన్వయాత్ ఉపమానస్య ఉపమేయేన సమాన విభక్తికత్వం సిద్ధ్యతి. సాధారణ ధర్మ సంబంధశ్చ విశేషణతయా అన్వయ క్వచిత్ విశేష్యతయా. ముక్తోదాహరణే విశేషణతయా అన్వయ విశేష్యతయా చంద్రయవ ముఖం ఆహ్లాదయతి ఆహ్లాదకం సుబంతం అత్ర ఆహ్లాదయతి తయంతస్థలం. అత్ర ఉపమాన చంద్రకర్తృక ఆహ్లాదాభిన్న ముఖకర్తృక ఆహ్లాద ఇది బోధ. అభేదేన అన్వయాత్ ఉపమానోపమేయో సమాన విభక్తికత్వం. సాధారణ ధర్మవాచకస్య నామత్వస్థలే విశేషణతయా అన్వయ. ఆఖ్యాతస్థలే ఆహ్లాదయతి వితయంతస్థలే విశేష్యతయా. ఏవం గజ ఇవ గచ్చతి చైత్ర ఉపమాన గజకర్తృక గమనాభిన్నం చైత్రకర్తృకం గమనం. వనం గజ ఇవ శూర సమరభూమిం గచ్చతి తత్ర కథం బోధ. ఉపమాన గజకర్తృక వనకర్మక గమనాభిన్నం శూరకర్తృక సమరభూమి గమనం ఇది ఏవం శబ్దబోధ. అత్ర సాధారణ ధర్మరూప గమనస్య విధేయతయా ఉపమా విధేయిక ధీహి జాయతే. వ్యాఘ్రైవ యః పురుషః సః గచ్చతి అత్ర ఉపమాన వ్యాఘ్రాభిన్న శూర పురుష కర్తృకం గమనం. ప్రకృతే శూరత్వాది సాధారణ ధర్మస్య ఉద్దేశ్యతయా ఉపమోద్దేశిక ధీహి పూర్వం ఉపమా విధేయికా ధీహి చందైవ ముఖం ఆహ్లాదయతి ఇతి స్థలే నవ్య ఆలంకారికాః ఏవం బోధం ఉపవర్ణయంతి. చంద్ర సాదృశ్య ప్రయోజకః ముఖకర్తృకః ఆహ్లాదః ఇతి. తేషాం మతే ఉపమానోపమేయోః సమానవచనకత్వం దుర్లభం భవతి. తయోః సమానాధికరణ్యం నాస్తి. తద్రీచ్య చంద్రపదార్థస్య కుత్ర అన్వయః నిరూపితత్వ సంబంధేన సాదృశ్యే అన్వయః. అతః సమానవచనకత్వం న ఘటతే. అత్ర శంకా క్రియతే. అస్మన్మతే ఉపమానోపమేయయోః సమానాధికరణ్యాభావాత్ యథా సమానవచనకత్వం కథమితి శంకా కృతా భవతా తదా భవన్మతేపి తుల్యయుక్త్య ఉపమానోపమేయోః స్వరూపతః భేదః వర్తతే. చంద్రత్వేన ముఖత్వేన అతః సామానాధికరణ్యం న సంభవతి కిల. అతః వైలక్షణ్యాత్ కథం తత్ర సమాన విభక్తి వచనకత్వ సిద్ధిః ఇతి ప్రశ్నః. తస్య సమాధానముచ్యతే. ఉపమాస్థలే యజ్ఞపి చంద్రముఖయోః స్వరూపతః భేదః తథాపి విశేషణతయా ప్రతీత సాధారణ ధర్మ నిమిత్త అభేదోపచారేణ అభేదః. అతః సామానాధికరణ్యస్య వక్తుం శక్యత్వేన కటం భీష్మం ఇత్యాది రీత్యా సమాన విభక్తికత్వం తత్ర వక్తుం శక్యతే ఉపపాదయితుం శక్యతే. అతయేవ కిముచ్యతే భేదాభేద ప్రధాన ఉపమా ఇతి వృద్ధైః ఉచ్యతే. యది సర్వదా అభేదే ఉపమానోపమేయ భావః తర్హి తద్గత భూయో ధర్మ పరిచ్ఛేద్యవత్వ రూప ఉపమేయత్వస్య తత్ర సంభవః నాస్తి. తద్గత భూయో ధర్మ పరిచ్ఛేద్యత్వ రూప ఉపమేయత్వం తత్ర ముక్తుం న శక్యతే. అతః తయోః సర్వదా భేదోపి న తస్మాత్ సాధారణ ధర్మ రూపేణ అభేదః తత్తద్ రూపేణ భేదః. ఇత్థం ఇవ శబ్దస్య ద్యోతకత్వం ఉపపాద్య పరరీత్య వాచకత్వం ప్రస్తూయతే. కశ్చిత్ ఏవం చింతయతి హరీతి కీం భుంక్ష్వ రాజన్ మాతేవ హితకారిణీం ఇచ్చాదు ఇవస్య సాదృశ్య వాచకత్వం ఇవ శబ్దార్థ సాదృశ్యే మాతుః అన్వయః. అతః ప్రాతిపదికార్థే ప్రథమైవ ద్యోతకత్వే శరైరుస్రైః తత్ర యథా
తద్వత్ ఉపమేయ సమాన విభక్తికత్వం ఉపమానస్య ప్రసజ్యేత మాతృశబ్దాత్ షష్ట్యాపత్తి ఇది నైవ శంకనీయం. కుతః ప్రతియోగి విశిష్ట సాదృశ్యవతః ఇవార్థత్వేన తదేకదేశే ప్రతియోగిని మాతుః అభేదేన అన్వయః. అతః భేదమూలక షష్ట్యాః అత్ర ప్రాప్తిరేవ నాస్తి. ఇది ఏవం రీత్యా ఇవస్య వాచకత్వం ప్రస్తోతి కశ్చిత్. అయమత్ర గ్రంథకారస్య ఆశయః మాతేవ హితకారిణీం ఇతి ప్రయోగః అసాధుః. క్రియాన్వయే ఏవ ప్రథమాయాః సాధుత్వం ప్రథమాయాః అపి కారకత్వం వర్తతే. అత ఏవ అనభిహితే ఇతి సూత్రే కిముక్తం తిం సమానాధికరణే ప్రథమా అభిహితే ప్రథమా ఇతి వార్తికద్వయం తత్ర. ఏవం సహ యుక్తే అప్రధానే ఇతి సూత్రే పుత్రేణ సహ ఆగతః పితా తత్ర ఉపపద విభక్తే కారక విభక్తిర్బలీయసి ఇతి న్యాయేన ప్రథమా సిద్ధౌ అప్రధాన గ్రహణ ప్రత్యాఖ్యాన పరం భాష్యం చ సంగచ్చతే ఇత్యన్యే ఇతి మంజూషాయాం ప్రతిపాదితం వర్తతే. క్రియాగత విశేషబోధక అతిరిక్త నిమాతస్థలే గమకసత్వే నిపాతానాం ద్యోతకత అన్యథా నిపాతానాం వాచకత ఇతి సిద్ధాంతః.